Part 1 of the audio CD recordings of shlokas of the book Golden Treasury of Shlokas Kanthabharanam, published by Parikh Parivar. Parikh Parivarena Prakashita Golden Treasury of Shlokas va Kanthabharanam iti pustika. Yasyaha shlokanam Shravan compact disc श्रेण्यां कृतं रूपान्तरं प्रथमो भागः। एकं शास्त्रं देवकी पुत्रगीतम्, एको देवो देवकी पुत्र एव, मन्त्रोऽप्येकस्तस्य नामानि यानि, कर्माप्येकं तस्य देवस्य सेवा। नाहं वसामि वैकुण्ठे योगिनां हृदयेन च, मद्भक्ता यत्र गायन्ति तत्र तिष्ठामि नारद। प्रार्थनामाला। कृष्ण तवास्मि, कृष्ण तवास्मि, कृष्ण तवास्मि। कराग्रे वसते लक्ष्मीः, करमूले सरस्वती, करमध्ये तु गोविन्दः, प्रभाते करदर्शनम्। समुद्रवसने देवी पर्वतस्तनमण्डले, विष्णुपत्नि नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। उद्धृतासि वराहेण विश्वाधारे वसुन्धरे, त्वं देहमलसम्बन्धात् अपराधं क्षमस्व मे। आयुर्बलं यशो वर्चः, प्रजाः पशून् वसूनि च, ब्रह्म प्रज्ञां च मेधां च त्वं नो देहि वनस्पते। वनस्पते मनुष्याणाम् उद्धृतास्यास्य शुद्धये, कृष्णसेवार्थकस्याशु मुखं मे विमलीकुरु। आपो नारायणोद्भूताः स्नाने सत्ययनं पुनः, तस्मान्नारायणं देवं स्नानकाले स्मरेद्बुधः। त्वं राजा सर्वतीर्थानां, त्वमेव जगतः पिता, याचितं देहि मे तीर्थं, सर्वपापैः प्रमुच्यते। नमामि गङ्गे तव पादपद्मं, सुरासुरैर्वन्दितदिव्यरूपं, भुक्तिं च मुक्तिं च ददासि नित्यं, भावानुसारेण सदा नराणाम्। पुष्कराद्यानि तीर्थानि गङ्गाद्याः सरितस्तथा, आगच्छन्तु पवित्राणि स्नानकाले सदा मम। श्रीकृष्णवल्लभे देवी यमुने तापहारिणि, सेवायै स्नातुमिच्छामि जलेऽस्मिन् सन्निधिं कुरु। गङ्गे च यमुने चैव गोदावरी सरस्वती। सरस्वति नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। गंगा सिन्धु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयू महेन्द्र तनया चर्मण्वती वेदिका क्षिप्रा वेद्रवती महासुरनदी ख्याता जया गण्डकी पूर्णा पुण्यजलैः समुद्रसहिताः कुर्वन्तु नो मङ्गलम्। गृह्णामि गोकुलाधीश चरणामृतमादरात् अतस्त्वत्सेवनासिद्ध्यै मयि दीने दयां कुरु। यन्मूले सर्वतीर्थानि यन्मध्ये सर्वदेवताः यदग्रे सर्ववेदाश्च तुलसी त्वां नमाम्यहम्। तुलसी श्री सखि शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये। सर्वेष्वारब्धकार्येषु त्रयस्त्रिभुवनेश्वराः देवा दिशन्तु नः सिद्धिं ब्रह्मेशान जनार्दनाः। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये। शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरुवे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु। दारिद्र्यं नोपजायते। ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः। कामदं मोक्षदं चैव ओंकाराय नमो नमः। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। वासनाद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीनाथः सर्वदा स्मर्यः सर्वलीलासमन्वितः भक्तैकहृदयस्थायी सकलः पुरुषोत्तमः। अस्माकं साधनं साध्यं श्रीनाथः शरणं मम। सम्पत्स्वापत्स्वपि सदा स्वाचार्य चरणोदितम्। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम्। राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनम्। अतुलितबलधामं स्वर्णशैलाभदेहं दनुजवनकृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिवरदूतं वातजातं नमामि। नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियतः प्रणतः स्मताम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। शरणागतदीनार्त परित्राणपरायणे। वन्दे सरस्वतीं देवीं मयूरासनमण्डिताम्। वीणावादननादेन रमयन्तीं जगत्त्रयम्। शयनादुत्थितो यस्तु कीर्तयेन्मधुसूदनम्। कीर्तनात्तस्य पापानि नाशमायान्त्यशेषतः। मङ्गलं भगवान् विष्णुर्मङ्गलं गरुडध्वजः। मङ्गलं पुण्डरीकाक्षो मङ्गलायतनं हरिः। त्रैलोक्यचैतन्यमयादिदेव श्रीनाथ विष्णो भवदाज्ञयैव। प्रातः समुत्थाय तव प्रियार्थं संसारयात्रामनुवर्तयिष्ये। ब्रह्मा मुरारीस्त्रिपुरान्तकारी भानुः शशिभूमिसुतो बुधश्च। गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम्। लक्ष्मीः कौस्तुभपारिजातकसुरा धन्वन्तरिश्चन्द्रमा। धेनुः कामदुघा सुरेश्वरगजो रम्भादिदेवाङ्गनाः। अश्वः सप्तमुखो विषं हरिधनुः शङ्खोऽमृतं चाम्बुधेः। रत्नानीति 14 प्रतिदिनं कुर्वन्तु नो मङ्गलम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक भीष्मदाल्भ्यान्। रुक्माङ्गदोद्भव विभीषण फाल्गुनादीन् पुण्यानिमान् परमभागवतान् स्मरामि। पुण्यश्लोको नलो राजा पुण्यश्लोको युधिष्ठिरः। पुण्यश्लोका च वैदेही पुण्यश्लोको जनार्दनः। अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषणः। कृपः परशुरामश्च सप्तैते चिरजीविनः। अहल्या द्रौपदी सीता तारा मन्दोदरी तथा। पञ्चकं नास्मरेन्नित्यं महापातकनाशनम्। उमा उषा च वैदेही रमा गङ्गेति पञ्चकम्। प्रातरेव स्मरेन्नित्यं सौभाग्यं वर्धते सदा। अयोध्या मथुरा माया काशी काञ्ची ह्यवन्तिका। पुरी द्वारावती चैव सप्तैता मोक्षदायिकाः। श्रोत्रियं सुभगां गां च यज्ञिमग्निचितिं तथा। प्रातरुत्थाय यः पश्येत् आपद्भ्यः स विमुच्यते। एतानि प्रातरुत्थाय संस्मरिष्यन्ति ये जनाः। सर्वपापैः प्रमुच्यन्ते स्वर्गलोकमवाप्नुयुः। विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियाज्ञविभूषिताय गौरीसुताय गणना। भक्तावासं स्मरेन्नित्यम् आयुकामार्थसिद्धये। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने। नमस्ते सते ते जगत्कारणाय नमस्ते चिते सर्वलोकाश्रयाय नमोऽद्वैततत्त्वाय मुक्तिप्रदाय नमो ब्रह्मणे व्यापिने शाश्वताय। त्वमेकं शरण्यं त्वमेकं वरेण्यं त्वमेकं जगत्पालकं स्वप्रकाशं त्वमेकं जगत्कर्तृपातृ प्रहर्तृ त्वमेकं परं निश्चलं निर्विकल्पं भयानां भयं भीषणं भीषणानां गतिप्राणिनां पावनं पावनानां महोच्चैः पदानां नियन्तृत्वमेकं परेषां परं रक्षणं रक्षणानां। वयं त्वां स्मरामो वयं त्वां भजामो वयं त्वां जगत्साक्षिरूपं नमामः। सदेकं निधानं निरालम्बमीशं भवाम्भोधिपोतं शरण्यं व्रजामः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। यस्य हस्ते गदा चक्रं गरुडो यस्य वाहनं शङ्खः करतले यस्य समे विष्णुः प्रसीदतु। नमस्ते भगवन् विष्णो लोकानां प्रभवाप्यय त्वं हि कर्ता ऋषिकेश संहर्ता चापराजितः। ॐ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। आकाशात् पतितं तोयं यथा गच्छति सागरम्। सर्वदेव नमस्कारः केशवं प्रति गच्छति। कृष्णो रक्षतु नो जगत्त्रयगुरुः कृष्णं नमस्याम्यहम्। कृष्णे नामरशत्रवो विनिहताः कृष्णाय तस्मै नमः। कृष्णादेव समुत्थितं जगदिदं कृष्णस्य दासोऽस्म्यहम्। कृष्णे तिष्ठति सर्वमेतदखिलं हे कृष्ण रक्षस्व माम्। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणम्। सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणि। गुञ्जा पुञ्जा भरणनिचयं चन्द्रकाली किरीटं गोत्रं वेत्रं करकमलयोः पूजितं चित्रवस्त्रम्। मध्ये पीतं वसनमपरं किङ्किणीं वक्रवेणीं नासामुक्तां धरति समुदे मेस्तु गोवर्धनेन्द्रः। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमू रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। वन्दे देवमुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। आत्मा त्वं गिरिजामतिः सहचराः प्राणः शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तत्तदखिलं शम्भो तवाराधनम्। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तां त्वां नतः स्म परिपालय देवि विश्वम्। शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतिं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। अन्नं ब्रह्मा रसो विष्णुः भोक्ता देवो महेश्वरः। एवं ज्ञात्वा तु यो भुङ्क्ते सोऽन्नदोषैर्न लिप्यते। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनम्। भुञ्जते ते त्वघं पापा ये पचन्त्यात्मकारणात्। ब्रह्मार्पणं ब्रह्म हविर्ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। यत्करोषि यदश्नासि यज्जुहोषि ददासि यत् यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। शुभं करोतु कल्याणम् आरोग्यं धनसम्पदः आत्मतत्त्वप्रबोधाय दीपज्योतिर्नमोऽस्तु ते। दीपज्योतिः परब्रह्म दीपज्योतिर्जनार्दनः। दीपो हरतु मे पापं दीपज्योतिर्नमोऽस्तु ते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः कृष्णाय शुद्धाय ब्रह्मणे परमात्मने योगेश्वराय योगाय त्वामहं शरणं गतः। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने संशिने ते नमः। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। पदे पदे या परिपूजकेभ्यः सद्यश्च मेधादिफलं ददाति तां सर्वपापप्रणाशिनीं। क्षयहेतुभूतां प्रदक्षिणां ते परितः करोमि। यानि कानि च पापानि जन्मान्तरकृतानि वै तानि सर्वाणि नश्यन्तु प्रदक्षिणपदे पदे। असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवर्षाखा लेखनी पत्रमुर्वी। लेखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानां ईश पारं नयाति। नानासुगन्धपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तः गृहाण परमेश्वर। आवाहनं न जानामि न जानामि विसर्जनम् पूजां चैव न जानामि क्षमस्व परमेश्वर। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देव परिपूर्णं तदस्तु मे। पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां पुण्डरीकाक्ष सर्वपापहरो हरिः। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर। गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्तिः पुण्योऽहं तव दर्शनात्। भवे भवे यथा भक्तिः पादयोस्तव जायते तथा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभो। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। श्रीकृष्ण शरणं मम दासोऽहं कृष्ण तवास्मि दासोऽहं कृष्ण तवास्मि दासोऽहं कृष्ण तवास्मि। बुद्धिप्रेरक श्रीकृष्णस्य पादपद्मं प्रसीदतु।